श्री विष्णुस्तोत्रम्। नमस्ते पुंडरीकाक्ष, नमस्ते विश्वभावन, नमस्ते स्तु हृषीकेश महापुरुषपूर्वज। येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं, लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं। न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः, योगिनो यं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम्। अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही, पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणम्। यस्य श्रोत्रे दिशा सर्वा, यच्चक्षुर्दिनकृच्छप्सि, ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम्। यन्मुखाद् ब्राह्मणा जाता, यद्बाह्वोर्भवन् नृपाः, वैश्या यस्योरुतो जाताः, पद्भ्यां सूत्रस्त्वजायत। मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा, प्राणेभ्यः पवनो जातो मुखादग्निराजायत। पापसन्दाहमात्रेण वदन्ति पुरुषं तुयम्, स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं। क्षीराब्धिसायिनं देवमनन्तमपराजितं, सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम्। पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च, सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम्। यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं, निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः। निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरं, यमामनन्ति योगीन्द्राः सर्वकारणकारणम्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः, त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः। निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु, हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम्। निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु, चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च, हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु। ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां, गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु। जगद्धितार्थं यो देहमदाद्धालीलया हरिः, यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु। यमामनन्ति वै सन्तः सर्वदानन्दविग्रहं, निर्गुणश्च गुणाधारः समे विष्णुः प्रसीदतु। परेशः परमानन्दः परात् परतरः प्रभुः, चिद्रूपश्च परिज्ञेयः समे विष्णुः प्रसीदतु। य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमं, सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। इति श्री विष्णुस्तोत्रम्। ॐ श्री विष्णुस्तोत्रम्। नमस्ते पुंडरीकाक्ष, नमस्ते विश्वभावन, नमस्ते स्तु हृषीकेश महापुरुषपूर्वज। येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं, लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं। न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः, योगिनो यं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम्। अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही, पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणम्। यस्य श्रोत्रे दिशा सर्वा, यच्चक्षुर्दिनकृच्छप्सि, ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम्। यन्मुखाद् ब्राह्मणा जाता,
यद्बाह्वोर्भवन्नृपाः वैश्या यस्यो ऋतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयं स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम् यद् ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरम् यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्त्रीन्त्रोलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहं निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्रीविष्णुस्तोत्रम्। ॐ श्रीविष्णुस्तोत्रम्। नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेस्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनो यं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वहि पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणं यस्य श्रोत्रे दिशः सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणं यन्मुखाद् ब्राह्मणा जाता यद्बाह्वोर्भवन्नृपाः वैश्या यस्यो ऋतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयं स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम्
यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरं यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहम् निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्री विष्णुस्तोत्रम्। ॐ श्री विष्णुस्तोत्रम्। नमस्ते पुंडरीकाक्ष नमस्ते विश्वभावन नमस्तेस्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनोऽयं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणं यस्य श्रोत्रे दिशः सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणं यन्मुखाद् ब्राह्मणा जाता यद्बाह्वोर्भवन् नृपाः वैश्या यस्योरुतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयं स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येना संस्तं वन्दे सर्वतोमुखम् यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरं यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च
हूयते च पुनरद्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहम् निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमम् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्री विष्णुस्तोत्रम्। ॐ श्री विष्णुस्तोत्रम्। नमस्ते पुंडरीकाक्ष नमस्ते विश्वभावन नमस्तेस्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनो यं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणम् यस्य श्रोत्रे दिशा सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम् यन्मुखाद् ब्राह्मणा जाता यद्बाह्वोर्भवन् नृपाः वैश्या यस्योरुतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयम् स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम् यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरं यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्त्रीन्त्रोलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनरद्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहम् निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमम् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्री विष्णुस्तोत्रम्।
श्रीविष्णुस्तोत्रम् नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनोऽयं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणम् यस्य श्रोत्रे दिशा सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम् यन्मुखाद् ब्राह्मणा जाता यद्बाह्वोर्भवन्नृपाः वैश्या यस्योरुतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयम् स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम् यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरं यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्त्रीन्त्रोलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहं निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्रीविष्णुस्तोत्रम्। ॐ श्रीविष्णुस्तोत्रम् नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनोऽयं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणम् यस्य श्रोत्रे दिशा सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम् यन्मुखाद् ब्राह्मणा जाता
यद्बाह्वोर्भवन्नृपाः वैश्या यस्यो ऋतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयं स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम् यद् ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमं निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरं यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः स्त्रीन्त्रोलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहं निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्रीविष्णुस्तोत्रम्। ॐ श्रीविष्णुस्तोत्रम्। नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेस्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रैतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनो यं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वही पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणं यस्य श्रोत्रे दिशः सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणं यन्मुखाद् ब्राह्मणा जाता यद्बाह्वोर्भवन्नृपाः वैश्या यस्यो ऋतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयं स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम्
यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमम् निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरम् यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहम् निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमम् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्रीविष्णुस्तोत्रम्। ॐ श्रीविष्णुस्तोत्रम्। नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्ते स्तु हृषीकेश महापुरुषपूर्वज येनेदमखिलं जातं यस्मिन् सर्वं प्रतिष्ठितं लयमेष्यति यत्रेतत् तं प्रपन्नोऽस्मि माधवं न जानन्ति वरं देवं सर्वे ब्रह्मादयः सुराः योगिनो यं प्रशंसन्ति तं वन्दे ज्ञानिरूपिणम् अन्तरिक्षं तु यन्नाभिर्द्योर्मूर्धा यस्य च वहि पादादभूच्च वै पृथिवी तं वन्दे विश्वरूपिणम् यस्य श्रोत्रे दिशः सर्वा यच्चक्षुर्दिनकृच्छप्सि ऋक्सामयजुषो येन तं वन्दे ब्रह्मरूपिणम् यन्मुखाद् ब्राह्मणा जाता यद्बाह्वोर्भवन् नृपाः वैश्या यस्योरुतो जाताः पद्भ्यां सूत्रस्त्वजायत मनसश्चन्द्रमा जातो दिनेशश्चक्षुषस्तथा प्राणेभ्यः पवनो जातो मुखादग्निराजायत पापसन्दाहमात्रेण वदन्ति पुरुषं तुयम् स्वभावविमलं शुद्धं निर्विकारं निरञ्जनं क्षीराब्धिसायिनं देवमनन्तमपराजितं सद्भक्तवत्सलं विष्णुं भक्तिगम्यं नमाम्यहम् पृथिव्यादीनि भूतानि तन्मात्राणि इन्द्रियाणि च सुसूक्ष्माणि च येन संस्तं वन्दे सर्वतोमुखम् यद ब्रह्मं परमं धाम सर्वलोकोत्तमोत्तमम् निर्गुणं परमं सूक्ष्मं प्रणतोऽस्मि पुनः पुनः निर्विकारमजं शुद्धं सर्वतो वह्निमीश्वरम् यमामनन्ति योगीन्द्राः सर्वकारणकारणम् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्यवयः निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु हृदयस्थोऽपि दूरस्थो मायया मोहितात्मनाम् निर्गुणः परमानन्दः समे विष्णुः प्रसीदतु चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च
हूयते च पुनरद्वाभ्यां समे विष्णुः प्रसीदतु ज्ञानिनां कर्मिणां चैव तथा भक्तिमतां नृणां गतिदाता विश्वभुग्यः सः मे विष्णुः प्रसीदतु जगद्धितार्थं यो देहमदाद्धालीलया हरिः यमरचयन्ति विबुधाः स मे विष्णुः प्रसीदतु यमामनन्ति वै सन्तः सर्वदानन्दविग्रहम् निर्गुणश्च गुणाधारः स मे विष्णुः प्रसीदतु परेशः परमानन्दः परात् परतरः प्रभुः चिद्रूपश्च परिज्ञेयः स मे विष्णुः प्रसीदतु य इदं कीर्तये नित्यं श्रोत्राणामुत्तमोत्तमम् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते इति श्रीविष्णुस्तोत्रम्।